अथातश्शस्त्रविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। षड्विंशतिस्सु कर्मारैः घटितानि यथाविधि शस्त्राणि रोमवाहीनि बाहुल्येनाङ्गुलानि षट्। षड्विंशतिस्सु कर्मारैर्घटितानि यथाविधि शस्त्राणि रोमवाहीनि बाहुल्येनाङ्गुलानि षट्। षड्विंशतिस्सु कर्मारैर्घटितानि यथाविधि शस्त्राणि रोमवाहीनि बाहुल्येनाङ्गुलानि षट्। षड्विंशतिस्सु कर्मारैर्घटितानि यथाविधि शस्त्राणि रोमवाहीनि बाहुल्येनाङ्गुलानि षट्। सुरूपाणि सुधाराणि सुग्रहाणि चकारयेत्। अकरालानि सुध्मात सुतीक्ष्णावर्तितेयसि। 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 समाहितमुखाग्राणि नीलाम्भोजच्छवीनि च नामानुगतरूपाणि सदा सन्निहितानि च। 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 स्वोन्मानार्धचतुर्थांश फलान्येकैकशोऽपि च प्रायो द्वित्राणि युञ्जीत तानि स्थानविशेषतः। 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 मण्डलाग्रं वृद्धिपत्रम् उत्पलाध्यर्थधारकेत्। सर्पैषण्यौ वेतसाख्यम् शरार्यास्य त्रिकूर्चकेत्। मण्डलाग्रं वृद्धिपत्रमुत्पलाध्यर्थधारकेत्।
सर्पैषण्यं वेतसाख्यं शरार्यास्य त्रिकूर्चके सर्पैषण्यं वेतसाख्यं शरार्यास्य त्रिकूर्चके मण्डलाग्रं वृद्धिपत्रमुत्पलाध्यर्धधारके सर्पैषण्यं वेतसाख्यं शरार्यास्य त्रिकूर्चके मण्डलाग्रं वृद्धिपत्रमुत्पलाध्यर्धधारके सर्पैषण्यं वेतसाख्यं शरार्यास्य त्रिकूर्चके कुशास्यं साटवदनम् अन्तर्वक्रार्धचन्द्रके व्रीहिमुखं कुठारी च शलाकाङ्गुलिशस्त्रके कुशास्यं साटवदनमन्तर्वक्रार्धचन्द्रके व्रीहिमुखं कुठारी च शलाकाङ्गुलिशस्त्रके कुशास्यं साटवदनमन्तर्वक्रार्धचन्द्रके व्रीहिमुखं कुठारी च शलाकाङ्गुलिशस्त्रके कुशास्यं साटवदनमन्तर्वक्रार्धचन्द्रके व्रीहिमुखं कुठारी च शलाकाङ्गुलिशस्त्रके बडिशङ्करपत्राख्यं कर्तरीनखशस्त्रकं दन्तलेखनकं सूच्यः कूर्चो नाम खजाह्वयम् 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 आरा चतुर्विधाकारा तथा स्यात् कर्णवेधनी आरा चतुर्विधाकारा तथा स्यात् कर्णवेधनी मण्डलाग्रं फले तेषां तर्जन्यन्तर्नखाकृति लेखने छेदने योज्यं पोथकीशुण्डिकादिषु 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 वृद्धिपत्रं क्षुराकारं छेदभेदनपाटने ऋज्वग्रमुन्नते शोभे गम्भीरे च तदन्यथा वृद्धिपत्रं क्षुराकारं छेदभेदनपाटने ऋज्वग्रमुन्नते शोभे गम्भीरे च तदन्यथा वृद्धिपत्रं क्षुराकारं छेदभेदनपाटने ऋज्वग्रमुन्नते शोभे गम्भीरे च तदन्यथा
वृद्धिपत्रं शुराकारं छेदभेदनपाटने ऋज्वग्रमुन्नते शोभे गम्भीरे च तदन्यथा नताग्रं पृष्ठतो दीर्घ ह्रस्ववक्त्रं यथाश्रयम् उत्पलाध्यर्थधाराख्ये भेदने छेदने तथा नताग्रं पृष्ठतो दीर्घह्रस्ववक्त्रं यथाश्रयम् उत्पलाध्यर्थधाराख्ये भेदने छेदने तथा नताग्रं पृष्ठतो दीर्घह्रस्ववक्त्रं यथाश्रयम् उत्पलाध्यर्थधाराख्ये भेदने छेदने तथा नताग्रं पृष्ठतो दीर्घह्रस्ववक्त्रं यथाश्रयम् उत्पलाध्यर्थधाराख्ये भेदने छेदने तथा सर्पास्यं घ्राणकर्णार्षः छेदनेऽर्धाङ्गुलं फले गतेरन्वेषणे श्लक्ष्णा गण्डूपदमुखैषणी सर्पास्यं घ्राणकर्णार्षश्छेदनेऽर्धाङ्गुलं फले गतेरन्वेषणे श्लक्ष्णा गण्डूपदमुखैषणी सर्पास्यं घ्राणकर्णार्षश्छेदनेऽर्धाङ्गुलं फले गतेरन्वेषणे श्लक्ष्णा गण्डूपदमुखैषणी सर्पास्यं घ्राणकर्णार्षश्छेदनेऽर्धाङ्गुलं फले गतेरन्वेषणे श्लक्ष्णा गण्डूपदमुखैषणी भेदनार्थे परासूची मुखामूलनिविष्टका वेतसंव्यधने श्राव्ये शरार्यास्य त्रिकूर्चके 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 कुशाटावदने श्राव्ये व्यङ्गुलं स्यात्तयोः फलम् तद्वदन्तर्मुखं तस्य फलमध्यर्धमङ्गुलम् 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 अर्धचन्द्राननं चैतत् तथाध्यर्धाङ्गुलं फले व्रीहिवक्त्रं प्रयोज्यं च तच्छिरोदरयोर्व्यधे
अर्धचन्द्राननं चैतत्तथाध्यर्धाङ्गुलं फलेत् अर्धचन्द्राननं चैतत्तथाध्यर्धाङ्गुलं फले व्रीहिवक्त्रं प्रयोज्यं च तच्छिरोदरयोर्व्यधेत् व्रीहिवक्त्रं प्रयोज्यं च तच्छिरोदरयोर्व्यधेत् अर्धचन्द्राननं चैतत्तथाध्यर्धाङ्गुलं फले व्रीहिवक्त्रं प्रयोज्यं च तच्छिरोदरयोर्व्यधेत् अर्धचन्द्राननं चैतत्तथाध्यर्धाङ्गुलं फलेत् व्रीहिवक्त्रं प्रयोज्यं च तच्छिरोदरयोर्व्यधेत् पृथुः कुठारी गोदन्त पृथुः कुठारी गोदन्त सदृशार्धाङ्गुलानना सदृशार्धाङ्गुलानना तयोर्ध्वदण्डया विध्येत् तयोर्ध्वदण्डया विध्येत् उपर्यस्थां स्थितां शिराम् उपर्यस्थां स्थितां शिराम् पृथुः कुठारी गोदन्त सदृशार्धाङ्गुलानना पृथुः कुठारी गोदन्त सदृशार्धाङ्गुलानना तयोर्ध्वदण्डया विध्येदुपर्यस्थां स्थितां शिराम् तयोर्ध्वदण्डया विध्येदुपर्यस्थां स्थितां शिराम् पृथुः कुठारी गोदन्त सदृशार्धाङ्गुलानना तयोर्ध्वदण्डया विध्येदुपर्यस्थां स्थितां शिराम् पृथुः कुठारी गोदन्त सदृशार्धाङ्गुलानना तयोर्ध्वदण्डया विध्येदुपर्यस्थां स्थितां शिराम् ताम्रीशलाकाद्विमुखी ताम्रीशलाकाद्विमुखी मुखे कुरुबकाकृतिः मुखे कुरुबकाकृतिः लिङ्गनाशं तया विध्येत् लिङ्गनाशं तया विध्येत् कुर्यादङ्गुलिशस्त्रकम् कुर्यादङ्गुलिशस्त्रकम् ताम्रीशलाकाद्विमुखी मुखे कुरुबकाकृतिः ताम्रीशलाकाद्विमुखी मुखे कुरुबकाकृतिः लिङ्गनाशं तया विध्येत् कुर्यादङ्गुलिशस्त्रकम् लिङ्गनाशं तया विध्येत् कुर्यादङ्गुलिशस्त्रकम् ताम्रीशलाकाद्विमुखी मुखे कुरुबकाकृतिः लिङ्गनाशं तया विध्येत् कुर्यादङ्गुलिशस्त्रकम् ताम्रीशलाकाद्विमुखी मुखे कुरुबकाकृतिः लिङ्गनाशं तया विध्येत् कुर्यादङ्गुलिशस्त्रकम् मुद्रिकानिर्गतमुखम् मुद्रिकानिर्गतमुखम् फले त्वर्धाङ्गुलायतम् फले त्वर्धाङ्गुलायतम् योगतो वृद्धिपत्रेण योगतो वृद्धिपत्रेण मण्डलाग्रेण वा समम् मण्डलाग्रेण वा समम् मुद्रिकानिर्गतमुखम् फले त्वर्धाङ्गुलायतम् मुद्रिकानिर्गतमुखम् फले त्वर्धाङ्गुलायतम् योगतो वृद्धिपत्रेण मण्डलाग्रेण वा समम् योगतो वृद्धिपत्रेण मण्डलाग्रेण वा समम् मुद्रिकानिर्गतमुखम् फले त्वर्धाङ्गुलायतम् योगतो वृद्धिपत्रेण मण्डलाग्रेण वा समम् मुद्रिकानिर्गतमुखम् फले त्वर्धाङ्गुलायतम् योगतो वृद्धिपत्रेण मण्डलाग्रेण वा समम् तत्प्रदेशिन्यग्रपर्व प्रमाणार्पणमुद्रिकम् सूत्रबद्धं गलस्रोतो रोगच्छेदनभेदने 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 ग्रहणे शुण्डिकार्मादेः
बडिशं सुनताननं बडिशं सुनताननं छेदे स्नां करपत्रं तु छेदे स्नां करपत्रं तु खरधारं दशाङ्गुलं खरधारं दशाङ्गुलं ग्रहणे शुण्डिकार्मादेर्बडिशं सुनताननं ग्रहणे शुण्डिकार्मादेर्बडिशं सुनताननं छेदे स्नां करपत्रं तु खरधारं दशाङ्गुलं छेदे स्नां करपत्रं तु खरधारं दशाङ्गुलं ग्रहणे शुण्डिकार्मादेर्बडिशं सुनताननं छेदे स्नां करपत्रं तु खरधारं दशाङ्गुलं ग्रहणे शुण्डिकार्मादेर्बडिशं सुनताननं छेदे स्नां करपत्रं तु खरधारं दशाङ्गुलं विस्तारेद्यङ्गुलं सूक्ष्म विस्तारेद्यङ्गुलं सूक्ष्मदन्तं सुत्सरुबन्धनं दन्तं सुत्सरुबन्धनं स्नायुसूत्रकचच्छेदे स्नायुसूत्रकचच्छेदे कर्तरी निभा कर्तरी निभा विस्तारेद्यङ्गुलं सूक्ष्मदन्तं सुत्सरुबन्धनं विस्तारेद्यङ्गुलं सूक्ष्मदन्तं सुत्सरुबन्धनं स्नायुसूत्रकचच्छेदे कर्तरी निभा स्नायुसूत्रकचच्छेदे कर्तरी निभा विस्तारेद्यङ्गुलं सूक्ष्मदन्तं सुत्सरुबन्धनं स्नायुसूत्रकचच्छेदे कर्तरी निभा विस्तारेद्यङ्गुलं सूक्ष्मदन्तं सुत्सरुबन्धनं स्नायुसूत्रकचच्छेदे कर्तरी निभा वक्त्रर्जुधारं द्विमुखं नखशस्त्रं नवाङ्गुलं सूक्ष्मशल्योद्धृतिच्छेद मेदप्रच्छानलेखने वक्त्रर्जुधारं द्विमुखं नखशस्त्रं नवाङ्गुलं वक्त्रर्जुधारं द्विमुखं नखशस्त्रं नवाङ्गुलं सूक्ष्मशल्योद्धृतिच्छेद मेदप्रच्छानलेखने वक्त्रर्जुधारं द्विमुखं नखशस्त्रं नवाङ्गुलं सूक्ष्मशल्योद्धृतिच्छेद मेदप्रच्छानलेखने वक्त्रर्जुधारं द्विमुखं नखशस्त्रं नवाङ्गुलं सूक्ष्मशल्योद्धृतिच्छेद मेदप्रच्छानलेखने एकधारं चतुष्कोणं प्रबद्धाकृतिचैकतः दन्तलेखनकं तेन शोधयेद्दन्तशर्कराम् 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 वृत्तागूढदृढाः पाशे तिस्रः सूच्योऽत्र सीवने मांसलानां प्रदेशानां त्र्यस्रात्र्यङ्गुलमायतात् वृत्तागूढदृढाः पाशे तिस्रः सूच्योऽत्र सीवने मांसलानां प्रदेशानां त्र्यस्रात्र्यङ्गुलमायतात्
वृत्तागूढदृढाः पाशे तिस्रः सूच्योऽत्र सीवने मांसलानां प्रदेशानां त्र्यस्रात्र्यङ्गुलमायता वृत्तागूढदृढाः पाशे तिस्रः सूच्योऽत्र सीवने मांसलानां प्रदेशानां त्र्यस्रात्र्यङ्गुलमायता अल्पमांसास्थिसन्धिस्थ व्रणानां द्व्यङ्गुलायता व्रीहिवक्त्रा धनुर्वक्त्रा पक्वामाशयमर्मसु अल्पमांसास्थिसन्धिस्थ व्रणानां व्यङ्गुलायता व्रीहिवक्त्रा धनुर्वक्त्रा पक्वामाशयमर्मसु अल्पमांसास्थिसन्धिस्थ व्रणानां व्यङ्गुलायता व्रीहिवक्त्रा धनुर्वक्त्रा पक्वामाशयमर्मसु अल्पमांसास्थिसन्धिस्थ व्रणानां व्यङ्गुलायता व्रीहिवक्त्रा धनुर्वक्त्रा पक्वामाशयमर्मसु सा सार्धद्व्यङ्गुला सर्व वृत्तास्ताश्चतुरङ्गुलाः कूर्चो वृत्तैकपीठस्थाः सप्ताष्टौ वा सुबन्धनाः सा सार्धद्व्यङ्गुला सर्ववृत्तास्ताश्चतुरङ्गुलाः कूर्चो वृत्तैकपीठस्थाः सप्ताष्टौ वा सुबन्धनाः सा सार्धद्व्यङ्गुला सर्ववृत्तास्ताश्चतुरङ्गुलाः कूर्चो वृत्तैकपीठस्थाः सप्ताष्टौ वा सुबन्धनाः सा सार्धद्व्यङ्गुला सर्ववृत्तास्ताश्चतुरङ्गुलाः कूर्चो वृत्तैकपीठस्थाः सप्ताष्टौ वा सुबन्धनाः सयोज्योनीलिकाव्यङ्गकेशशातेषु कुट्टने अर्धाङ्गुलमुखैर्वृत्तैः अष्टाभिः कण्टकैः खजः सयोज्योनीलिकाव्यङ्गकेशशातेषु कुट्टने अर्धाङ्गुलमुखैर्वृत्तैरष्टाभिः कण्टकैः खजः सयोज्योनीलिकाव्यङ्गकेशशातेषु कुट्टने अर्धाङ्गुलमुखैर्वृत्तैरष्टाभिः कण्टकैः खजः सयोज्योनीलिकाव्यङ्गकेशशातेषु कुट्टने अर्धाङ्गुलमुखैर्वृत्तैरष्टाभिः कण्टकैः खजः पाणिभ्यां मध्यमानेन घ्राणात्तेन हरेदसृक् व्यधनं कर्णपालीनां यूथिकामुकुलाननं पाणिभ्यां मध्यमानेन घ्राणात्तेन हरेदसृक् व्यधनं कर्णपालीनां यूथिकामुकुलाननं पाणिभ्यां मध्यमानेन घ्राणात्तेन हरेदसृक् व्यधनं कर्णपालीनां यूथिकामुकुलाननं पाणिभ्यां मध्यमानेन घ्राणात्तेन हरेदसृक् व्यधनं कर्णपालीनां यूथिकामुकुलाननम् आरार्धाङ्गुलवृत्तास्य तत्प्रवेशातथोर्ध्वतः
चतुरस्रा तया विध्येत् चतुरस्रातया विध्येत् शोभं पक्वामसंशये शोभं पक्वामसंशये आरार्धाङ्गुलवृत्ता स्यात् तत्प्रवेशा तथोर्ध्वतः आरार्धाङ्गुलवृत्ता स्यात् तत्प्रवेशा तथोर्ध्वतः चतुरस्रातया विध्येत् शोभं पक्वामसंशये चतुरस्रातया विध्येत् शोभं पक्वामसंशये आरार्धाङ्गुलवृत्ता स्यात् तत्प्रवेशा तथोर्ध्वतः चतुरस्रातया विध्येत् शोभं पक्वामसंशये आरार्धाङ्गुलवृत्ता स्यात् तत्प्रवेशा तथोर्ध्वतः चतुरस्रातया विध्येत् शोभं पक्वामसंशये कर्णपालीं च बहलां बहलायाश्च शस्यते सूचीत्रिभागसुषिरा त्र्यङ्गुलाकर्णवेधनी कर्णपालीं च बहलायाश्च शस्यते सूचीत्रिभागसुषिरा त्र्यङ्गुलाकर्णवेधनी कर्णपालीं च बहलायाश्च शस्यते सूचीत्रिभागसुषिरा त्र्यङ्गुलाकर्णवेधनी कर्णपालीं च बहलायाश्च शस्यते सूचीत्रिभागसुषिरा त्र्यङ्गुलाकर्णवेधनी जलौकः क्षारदहन काचोपलनखादयः अलौह्यान्यनुशस्त्राणि तान्येवं च विकल्पयेत् जलौकः क्षारदहन काचोपलनखादयः अलौहान्यनुशस्त्राणि तान्येवं च विकल्पयेत् जलौकः क्षारदहन काचोपलनखादयः अलौहान्यनुशस्त्राणि तान्येवं च विकल्पयेत् जलौकः क्षारदहन काचोपलनखादयः अलौहान्यनुशस्त्राणि तान्येवं च विकल्पयेत् अपराण्यपि यन्त्रादीनि उपयोगं च यौगिकम् उत्पाट्यपाट्यसीव्यैष्य लेख्यप्रच्छानकुट्टनम् अपराण्यपि यन्त्रादीन् उपयोगं च यौगिकम् उत्पाट्यपाट्यसीव्यैष्य लेख्यप्रच्छानकुट्टनम् अपराण्यपि यन्त्रादीन् उपयोगं च यौगिकम् उत्पाट्यपाट्यसीव्यैष्य लेख्यप्रच्छानकुट्टनम् अपराण्यपि यन्त्रादीन् उपयोगं च यौगिकम् उत्पाट्यपाट्यसीव्यैष्य लेख्यप्रच्छानकुट्टनम् छेद्यं भेद्यं यथोमन्थः ग्रहोदाहश्च तत्क्रियाः कुण्ठखण्डतनुस्थूल ह्रस्वदीर्घत्ववक्रताः छेद्यं भेद्यं व्यधोमन्थो ग्रहोदाहश्च तत्क्रियाः कुण्ठखण्डतनुस्थूल ह्रस्वदीर्घत्ववक्रताः छेद्यं भेद्यं व्यधोमन्थो ग्रहोदाहश्च तत्क्रियाः कुण्ठखण्डतनुस्थूल ह्रस्वदीर्घत्ववक्रताः
छेद्यं भेद्यं व्यधो मन्थो ग्रहो दाहश्च तत्क्रियाः कुण्ठखण्डतनुस्थूलह्रस्वदीर्घत्ववक्रताः शस्त्राणां खरधारत्वम् अष्टौ दोषाः प्रकीर्तिताः छेदभेदनलेख्यार्थम् शस्त्रं वृन्तफलान्तरे शस्त्राणां खरधारत्वमष्टौ दोषाः प्रकीर्तिताः छेदभेदनलेख्यार्थं शस्त्रं वृन्तफलान्तरे शस्त्राणां खरधारत्वमष्टौ दोषाः प्रकीर्तिताः छेदभेदनलेख्यार्थं शस्त्रं वृन्तफलान्तरे शस्त्राणां खरधारत्वमष्टौ दोषाः प्रकीर्तिताः छेदभेदनलेख्यार्थं शस्त्रं वृन्तफलान्तरे तर्जनीमध्यमाङ्गुष्ठैः गृह्णीयात्सु समाहितः विस्रावणानि वृन्ताग्रे तर्जन्यङ्गुष्ठकेन च तर्जनीमध्यमाङ्गुष्ठैर्गृह्णीयात्सु समाहितः विस्रावणानि वृन्ताग्रे तर्जन्यङ्गुष्ठकेन च तर्जनीमध्यमाङ्गुष्ठैर्गृह्णीयात्सु समाहितः विस्रावणानि वृन्ताग्रे तर्जन्यङ्गुष्ठकेन च तर्जनीमध्यमाङ्गुष्ठैर्गृह्णीयात्सु समाहितः विस्रावणानि वृन्ताग्रे तर्जन्यङ्गुष्ठकेन च तलप्रच्छन्नवृन्ताग्रं ग्राह्यं व्रीहिमुखं मुखे मूलेष्वाहरणार्थानि क्रियासौकर्यतोपरम् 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 स्यान्नवाङ्गुलविस्तारः सुघनो द्वादशाङ्गुलः क्षौमपत्रोर्णकौशेय दुकूलमृदुचर्मजः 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 विन्यस्तपाशः सुस्यूतः सान्तरोर्णास्थशस्त्रकः शलाकापिहितास्यश्च शस्त्रकोशः सुसञ्चयः विन्यस्तपाशः सुस्यूतः सान्तरोर्णास्थशस्त्रकः
शलाकापिहितास्यश्च शस्त्रकोशस्सु सञ्चयः शलाकापिहितास्यश्च शस्त्रकोशस्सु सञ्चयः विन्यस्तपाशस्सु स्यूतः सान्तरोर्णास्थशस्त्रकः शलाकापिहितास्यश्च शस्त्रकोशस्सु सञ्चयः विन्यस्तपाशस्सु स्यूतः सान्तरोर्णास्थशस्त्रकः शलाकापिहितास्यश्च शस्त्रकोशस्सु सञ्चयः जलौकसस्तु सुखिनां रक्तस्रावाय योजयेत् दुष्टाम्बुमत्स्यभेकाहि शवकोथमलोद्भवाः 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 रक्ताश्वेताभृशं कृष्णाः चपलास्थूलपिच्छिलाः राजयोरोमशाश्चताः रक्ताश्वेताभृशं कृष्णाश्चपलास्थूलपिच्छिलाः इन्द्रायुधविचित्रोर्ध्वराजयोरोमशाश्चताः रक्ताश्वेताभृशं कृष्णाश्चपलास्थूलपिच्छिलाः इन्द्रायुधविचित्रोर्ध्वराजयोरोमशाश्चताः रक्ताश्वेताभृशं कृष्णाश्चपलास्थूलपिच्छिलाः इन्द्रायुधविचित्रोर्ध्वराजयोरोमशाश्चताः सविषावर्जयेत्ताभिः कण्डूपाकज्वरभ्रमाः विषपित्तास्रनुत्कार्यं तत्र शुद्धाम्बुजाः पुनः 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 निर्विशाशैवलस्यावाः वृत्तानीलोर्ध्वराजयः कषायपृष्ठास्तन्वङ्ग्यः किञ्चित् पीतोदराश्च याः निर्विशाशैवलस्यावा वृत्तानीलोर्ध्वराजयः कषायपृष्ठास्तन्वङ्ग्यः किञ्चित् पीतोदराश्च याः निर्विशाश्चैवलस्यावा वृत्तानीलोर्ध्वराजयः कषायपृष्ठास्तन्वङ्ग्यः किञ्चित् पीतोदराश्च याः निर्विशाशैवलस्यावा वृत्तानीलोर्ध्वराजयः कषायपृष्ठास्तन्वङ्ग्यः किञ्चित् पीतोदराश्च याः ता अप्यसम्यग्वमनात् क्रततं च निपातनात्
प्रततं च निपातनात् सीदन्ति सलिलं प्राप्य रक्तमत्ता इति त्यजेत् ता अप्यसम्यग्वमनात् प्रततं च निपातनात् सीदन्ति सलिलं प्राप्य रक्तमत्ता इति त्यजेत् ता अप्यसम्यग्वमनात् प्रततं च निपातनात् सीदन्ति सलिलं प्राप्य रक्तमत्ता इति त्यजेत् ता अप्यसम्यग्वमनात् प्रततं च निपातनात् सीदन्ति सलिलं प्राप्य रक्तमत्ता इति त्यजेत् अथेतरानिशाकल्कयुक्तेऽम्भसि परिप्लुताः अवन्ति सोमे तक्रेवा पुनश्चाश्वासिता जले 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 लागयेद्धृतमृत्स्तन्य रक्तशस्त्रनिपातनैः पिबन्तीरुन्नतस्कन्धाः छादयेन्मृदुवाससा लागयेद्धृतमृत्स्तन्य रक्तशस्त्रनिपातनैः पिबन्तीरुन्नतस्कन्धाश्छादयेन्मृदुवाससा लागयेद्धृतमृत्स्तन्य रक्तशस्त्रनिपातनैः पिबन्तीरुन्नतस्कन्धाश्छादयेन्मृदुवाससा लागयेद्धृतमृत्स्तन्य रक्तशस्त्रनिपातनैः पिबन्तीरुन्नतस्कन्धाश्छादयेन्मृदुवाससा सम्पृक्ताद्दुष्टशुद्धास्रात् जलौकादुष्टशोणितम् आदत्ते प्रथमं हंसः क्षीरं क्षीरोदकादिव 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 गुल्मार्शो विद्रधीन् कुष्ठवातरक्तगलामयान् नेत्ररुग्विषवीसर्पान् शमयन्ति जलौकसः गुल्मार्शो विद्रधीन् कुष्ठवातरक्तगलामयान् नेत्ररुग्विषवीसर्पान् शमयन्ति जलौकसः गुल्मार्शो विद्रधीन् कुष्ठवातरक्तगलामयान् नेत्ररुग्विषवीसर्पान् शमयन्ति जलौकसः
गुल्मार्शो विद्रधीन् कुष्ठवातरक्तगलामयान् नेत्ररुग्विषवी सर्पान् शमयन्ति जलौकसः दंशस्यतोदे कण्ड्वां वा मोक्षयेद्वामयेच्च ताम् पटुतैलाक्तवदनां श्लक्ष्णकण्डनरूषितां दंशस्यतोदे कण्ड्वां वा मोक्षयेद्वामयेच्च ताम् पटुतैलाक्तवदनां श्लक्ष्णकण्डनरूषितां दंशस्यतोदे कण्ड्वां वा मोक्षयेद्वामयेच्च ताम् पटुतैलाक्तवदनां श्लक्ष्णकण्डनरूषितां दंशस्यतोदे कण्ड्वां वा मोक्षयेद्वामयेच्च ताम् पटुतैलाक्तवदनां श्लक्ष्णकण्डनरूषिताम् रक्षन् रक्तमदाद्भूयः सप्ताहं तानपातयेत् पूर्ववत्पटुतादार्ढ्यं सम्यग्वान्ते जलौकसां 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 क्लमोतियोगान्मृत्युर्वा दुर्वान्ते स्तब्धतामदः अन्यत्रान्यत्र तास्थाप्याः घटे मृत्स्नाम्बुगर्भिणि क्लमोतियोगान्मृत्युर्वा दुर्वान्ते स्तब्धतामदः अन्यत्रान्यत्र तास्थाप्या घटे मृत्स्नाम्बुगर्भिणि क्लमोतियोगान्मृत्युर्वा दुर्वान्ते स्तब्धतामदः अन्यत्रान्यत्र तास्थाप्या घटे मृत्स्नाम्बुगर्भिणि क्लमोतियोगान्मृत्युर्वा दुर्वान्ते स्तब्धतामदः अन्यत्रान्यत्र तास्थाप्या घटे मृत्स्नाम्बुगर्भिणि लालादिकोऽथनाशार्थं सविशास्युस्तदन्वयात् अशुद्धौ श्रावयेद्दंशान् हरिद्रागुडमाक्षिकैः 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 शतधौताद्यपि च वः ततो लेपाश्च शीतलाः दुष्टरक्तापगमनात् सद्यो रागरुजां शमः
शतधौताद्यपि च वस्ततो लेपाश्च शीतलाः शतधौताद्यपि च वस्ततो लेपाश्च शीतलाः दुष्टरक्तापगमनात् सद्यो रागरुजां शमः दुष्टरक्तापगमनात् सद्यो रागरुजां शमः शतधौताद्यपि च वस्ततो लेपाश्च शीतलाः दुष्टरक्तापगमनात् सद्यो रागरुजां शमः शतधौताद्यपि च वस्ततो लेपाश्च शीतलाः दुष्टरक्तापगमनात् सद्यो रागरुजां शमः अशुद्धं चलितं स्थानात् स्थितं रक्तं व्रणाशयेत् व्यम्ली भवेत् पर्युषितं तस्मात् तत्स्रावयेत् पुनः अशुद्धं चलितं स्थानात् स्थितं रक्तं व्रणाशयेत् व्यम्ली भवेत् पर्युषितं तस्मात् तत्स्रावयेत् पुनः अशुद्धं चलितं स्थानात् स्थितं रक्तं व्रणाशयेत् व्यम्ली भवेत् पर्युषितं तस्मात् तत्स्रावयेत् पुनः अशुद्धं चलितं स्थानात् स्थितं रक्तं व्रणाशयेत् व्यम्ली भवेत् पर्युषितं तस्मात् तत्स्रावयेत् पुनः युञ्जान्नालाबुघटिका रक्ते पित्तेन दूषिते तासामनलसंयोगात् युञ्ज्यात्तु कफवायुना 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 कफेन दुष्टं रुधिरं न शृङ्गेण विनिर्हरेत् स्कन्नत्वाद्वातपित्ताभ्यां दुष्टं शृङ्गेण निर्हरेत् कफेन दुष्टं रुधिरं न शृङ्गेण विनिर्हरेत् स्कन्नत्वाद्वातपित्ताभ्यां दुष्टं शृङ्गेण निर्हरेत् कफेन दुष्टं रुधिरं न शृङ्गेण विनिर्हरेत् स्कन्नत्वाद्वातपित्ताभ्यां दुष्टं शृङ्गेण निर्हरेत् कफेन दुष्टं रुधिरं न शृङ्गेण विनिर्हरेत् स्कन्नत्वाद्वातपित्ताभ्यां दुष्टं शृङ्गेण निर्हरेत् गात्रं बद्धो परिदृढं रज्ज्वापट्टेन वा समम् स्नायुसन्ध्यस्थिमर्माणि त्यजन् प्रच्छानमाचरेत् गात्रं बद्धो परिदृढं रज्ज्वापट्टेन वा समम् स्नायुसन्ध्यस्थिमर्माणि त्यजन् प्रच्छानमाचरेत् गात्रं बद्धो परिदृढं रज्ज्वापट्टेन वा समम् स्नायुसन्ध्यस्थिमर्माणि त्यजन् प्रच्छानमाचरेत् गात्रं बद्धो परिदृढं रज्ज्वापट्टेन वा समम् स्नायुसन्ध्यस्थिमर्माणि त्यजन् प्रच्छानमाचरेत् अधोदेशप्रविसृतैः
पदैरुपरिगामिभिः पदैरुपरिगामिभिः नगाढघनतिर्यग्भिः नगाढघनतिर्यग्भिः न पदे पदमाचरन् न पदे पदमाचरन् अधोदेशप्रविसृतैः पदैरुपरिगामिभिः अधोदेशप्रविसृतैः पदैरुपरिगामिभिः नगाढघनतिर्यग्भिर्न पदे पदमाचरन् नगाढघनतिर्यग्भिर्न पदे पदमाचरन् अधोदेशप्रविसृतैः पदैरुपरिगामिभिः नगाढघनतिर्यग्भिर्न पदे पदमाचरन् अधोदेशप्रविसृतैः पदैरुपरिगामिभिः नगाढघनतिर्यग्भिर्न पदे पदमाचरन् प्रच्छानेनैकदेशस्थं ग्रथितं जलजन्मभिः हरेच्छृङ्गादिभिः सुप्तम् असृग्व्यापि शिराव्यधैः प्रच्छानेनैकदेशस्थं ग्रथितं जलजन्मभिः हरेच्छृङ्गादिभिः सुप्तमसृग्व्यापि शिराव्यधैः प्रच्छानेनैकदेशस्थं ग्रथितं जलजन्मभिः हरेच्छृङ्गादिभिः सुप्तमसृग्व्यापि शिराव्यधैः प्रच्छानेनैकदेशस्थं ग्रथितं जलजन्मभिः हरेच्छृङ्गादिभिः सुप्तमसृग्व्यापि शिराव्यधैः प्रच्छानं पिण्डिते वा स्यात् अवगाढे जलौकसः त्वक्स्थेलाबुघटीशृङ्गं शिरैव व्यापके सृजि प्रच्छानं पिण्डिते वा स्यादवगाढे जलौकसः त्वक्स्थेलाबुघटीशृङ्गं शिरैव व्यापके सृजि प्रच्छानं पिण्डिते वा स्यादवगाढे जलौकसः त्वक्स्थेलाबुघटीशृङ्गं शिरैव व्यापके सृजि प्रच्छानं पिण्डिते वा स्यादवगाढे जलौकसः त्वक्स्थेलाबुघटीशृङ्गं शिरैव व्यापके सृजि वातादिधामवाशृङ्ग जलौकोलाबुभिः क्रमात् सतासृजः प्रदेहाद्यैः शीतैः स्याद्वायुकोपतः वातादिधामवाशृङ्ग जलौकोलाबुभिः क्रमात् स्रतासृजः प्रदेहाद्यैः शीतैः स्याद्वायुकोपतः वातादिधामवाशृङ्ग जलौकोलाबुभिः क्रमात् स्रतासृजः प्रदेहाद्यैः शीतैः स्याद्वायुकोपतः वातादिधामवाशृङ्ग जलौकोलाबुभिः क्रमात् स्रतासृजः प्रदेहाद्यैः शीतैः स्याद्वायुकोपतः सतोदकण्डूशोभस्तं सर्पिषोष्णेन सेचयेत् सतोदकण्डूशोभस्तं सर्पिषोष्णेन सेचयेत् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने शस्त्रविधिर्नाम षड्विंशोऽध्यायः।